प्रिय भक्तों, बुधवार का दिन गौरी पुत्र भगवान गणेश जी का दिन माना गया है। आज हम आपको गजानन महाराज का एक ऐसा दिव्य मंत्र सुनाने वाले हैं जो मंत्र आपकी स्थिति और मन की इच्छा पूर्ण करने वाला है। प्रिय भक्तों, हमारे हिंदू धर्म में गणेश भगवान को प्रथम पूज्य देव माना गया है। गणेश जी की पूजा के बगैर कोई भी अनुष्ठान अधूरा रहता है, पूजा अधूरी रहती है। इसीलिए इनको मंगलकर्ता विघ्नहर्ता कहा गया है। जिनके ऊपर भगवान गणेश की कृपा होती है उस घर के सदस्यों के ऊपर कोई परेशानी कभी नहीं आती है। उस घर में मंगल हमेशा बना रहता है, शुभ कार्य होता रहता है। प्रिय भक्तों, अगर आप गरीबी से परेशान हैं या फिर बीमारियों से पीड़ित रहते हैं, दवाएं काम नहीं करती हैं, हजारों रुपए खर्च हो जाते हैं फिर भी लाभ नहीं हो रहा है, तो गणेश भगवान के इस चमत्कारी मंत्र का प्रतिदिन 108 बार जाप या श्रवण आज से ही शुरू कर दो। जीवन खुशियों से भर जाएगा, गरीबी से मुक्ति मिलेगी, गरीबी से मुक्ति मिलेगी, कर्ज बहुत जल्दी समाप्त हो जाएगा। प्यारे भक्तों, गजानन भगवान का ये मंत्र इतना शक्तिशाली है, सच्चे मन से अगर आप इस मंत्र का 108 बार श्रवण करते हैं तो गणेश जी अपने भक्तों के सभी कष्ट दूर कर देते हैं, भक्त की सभी मनोकामनाएं पूरी कर देते हैं। प्रिय भक्तों, आइए भगवान गणेश के इस मंत्र को पूरी श्रद्धा और पूरे विश्वास के साथ 108 बार यानी कि एक माला सुनते हैं। लेकिन उससे पहले गजानन महाराज के सभी भक्तों से निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक कीजिएगा और गणेश भगवान को पसंद करते हैं तो जय गणेश देवा लिख दीजिएगा कमेंट में, और साथ ही साथ आप वीडियो को लाइक जरूर कीजिएगा। मंत्र है अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः। सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं। पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थं पूजितो यः सुरासुरैः सर्वविघ्नचच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। अभिप्रेतार्थ सिद्धार्थम पूजितो यः सुरासुरैः सर्वविघ्न चच्छिदे तस्मै गणाधिपतये नमः। इति पाठं संपूर्णम्। इस प्रकार से गणेश भगवान का मंत्र रोज 108 बार श्रवण कीजिए और जीवन की सभी परेशानियों से मुक्ति पाइए। बोलिए प्रेम से गणपति बप्पा मोरया। कमेंट में भी जरूर लिखिए। आप देख रहे हैं हिंदू देवी देवताओं का चैनल जीवन जीने।